ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् चिन्तामणिप्रकटसद्मसुकल्पवृक्ष लक्षावृतेषु सुरवीर अभिपालयन्तम् लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि वेणुकनन्त अरविन्ददलायताक्षं बर्हावतं समसितं बुधसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसदवनमाल्यवंशी रत्नङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मयस्यदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतवच्युतो अनादि अनन्तरूपम् आदं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभो अदुर्लभो आत्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि पन्थास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनुष्यो मुनिपुङ्गवानं सोऽहपस्ति यत्प्रपोदशिं विचिन्ततत्ते गोविन्दमादिपुरुषं तमहं भजामि एकः पश्यो रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचया जदन्तो अण्डान्तरस्थो परमाणुचयन्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि जद्भावभावितो धियमनुजस्तथैव सम्प्रापरूपो महिमा सन्निजानुभूषा सूक्तैर्जमेवो निगमप्रथितैस्तवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयो रसप्रतिभावितावि स्थावे जयेवो निजरूपोतया कलावि गोलोको एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनोच्छुरितो भक्तिविलोचनेन सन्तो सदैव हृदयेषु विलोकयन्ति जंसामुसुन्दरो अचिन्त्यगुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारो करद्भुवनेषु किन्तु कृष्णो स्वयं समभवद परमपुमानजो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिशेषो वसुधादिविभूतिविभिन्नं तद्ब्रह्म निष्कलो अनन्त अशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि माया हि यस्य जगदण्डशतानि सूते त्रैगुण्यतदिशयो वेतवितायमाना सत्यावलम्बी परसत्यं विशुद्धसत्यं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयो रसात्मोतया मनोषु प्राणिनं प्रतिफलनस्मरणामुपेतो लीला इतेनो भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं
तमहं भजामि गोलोकनम्नि निजधम्नि तले च तस्यो देवि महिषो हरिधामसु तेषु तेषु ते ते प्रभावनीचया विहितश्च जेन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थिति प्रलय साधन शक्तिरेका छायेव जस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि जस्य च चेष्टुते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधि विकारविशेषजोगद् सञ्जायते नहि तत् पृथगस्ति हेतो जसम्भूतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपार्चिरे बोहि दशान्तरमो भूपेत्तो दीपायते ब्रवीत्तो हेतु समानधर्मा जस्तादृगे बहि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि जाकारणर्णवो जले भजति स्म जोगो निद्रामनन्तजगदण्डसरोमकूपो आधारशक्तिवलम्बपरांशमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि जस्यैकनिशशितकालमथावलम्बो जीवन्ति लोमविलोच जगदण्डनाथा विष्णुर्महान् स इह जस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भाषान् यथा शशोकलेषु निजेषु तेजो श्रियं कियत् प्रकटयतोऽपि जद्रदत्रो ब्रह्मा च एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि जत्पादपल्लवजुगं विनिधाय कुम्भो दण्डे प्रणाम समाय सगनोऽधिराज विघ्नान् विहन्तमलमश्च जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महि गगनम्बुमरुदिशस्य कालस्ततात्मनो स्थितिजगत्त्रयानि यस्माद् भवन्ति बिभन्ति विशन्ति यञ्च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेषो सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषु तेजा यस्सा गया भ्रमति संभृतो कालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्माहतो पापो नीचयो श्रुतयस्तपांसि ब्रह्मादिकीटो पतगावधयश्च जीवा जद्दत्र मात्रो विभव प्रकोट प्रभावा गोविन्दमादिपुरुषं तमहं भजामि जस्वृन्दगोपमथवेन्द्रमहोशकर्म बन्धानुरूपो फलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजं गोविन्दमादिपुरुषं तमहं भजामि क्रोधकामो सहजप्रणयादिवीति वात्सल्यमोहो गुरुगौरवसेव्यभावै सञ्चिततस्य सदृशिं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रीयोकान्तो परमपुरुषो कल्पोतरवो द्रुमभूमिश्चिन्तामणि गणमयि तयममृतम् कथागानं नाट्यं गमनोऽपि वंशीप्रियो सखी चिदानन्दं ज्योति परमपि तदासादमपि च सजात्र श्रीराधि स्रवति सुरविवश्च
सुमहान् निमेषार्धाक्षो मा व्रजति नहि यत्रापि समायो भजसेतो दीपं तमहमिह गोलोकमितेजं विदन्तस्ते सन्तो क्षितिविरलोचरा कतिपये ईश्वरः परमकृष्ण सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्द सर्वकारणकारणम्।